जागृतभ्यश्च वो नमो नमः चित्ताभ्यो दामभ्यश्च वो नमो समाभ्यो समापतिभ्यश्च वो व्यापतिभ्यश्च वो नमो नमः गणेभ्यो गणपतिभ्यश्च वो नमो नमः विरूपेभ्य विश्वरूपेभ्यश्च वो नमो नमः रजनेभ्यः रजपतिभ्यश्च वो नमो नमः सेनाभ्यश्च सेनानीभ्यश्च वो नमो नमः शत्रुभ्यः संग्रहेतुभ्यश्च वो नमो नमः तक्षभ्योभ्यश्च वो नमो नमः कुलालेभ्यः कर्मालेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः ऋषुभ्यो ब्रह्मभ्यश्च वो मृगयभ्यश्च वो नमो नमः सभ्य स्वपतिभ्यश्च वो नमः नमो भवाहि पशुपतये नमो शतधन्वने नमो गिरिशाचिनिष्टा बृहते च वर्षे वृद्धाय समृद्धने च नमः अग्र्याय कृतमात्मन आशवे चादिराय नमः शीघ्रियाय च शीघ्राय नमः ऊर्ण्याय च वसन्याय नमः